मुदाकरात् मोदकं सदा मुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशते भदैत्यकं नथा सुभासुनाशकं नमामितं विनायकं न तेतरातिभीकरं नमोदिता मत्सुरारि निर्जरं नताधिकापदोत्तरं सुरेश्वरं विधीश्वर गजेश्वरं गणेश्वर महेश्वरं तमाश्रये परात् परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैद्यकुञ्जरं दरेतरो वरे भवद्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्करम् अचिञ्चनाति मार्जनं चिरन्तनोतिभाजनं पुरारि पूर्वनन्दनं सुरारिगर्वचर्वणम् पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं कृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योमहं प्रजल्पतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोगतमदोषतां सुसायिति सुपुत्रता समाहितायुरष्टभूतिमाप्युवैति सोचिरात् शतां सुसाहितीं सुपुत्रता समाहितायुरष्टभूतिम् अभ्युपैति सुचिरा